शुभ मध्यान अत्र अजंत स्त्रीलिंग शब्दाः पश्यामः आकारान्त रमा अर्थ लक्ष्मी शब्द अत्र एकवचनं द्विवचनं तथा बहुवचनं अहम् लिखितवती अत्र प्रथमा द्वितीया तृतीया चतुर्थी पंचमी षष्ठी सप्तमी संबोधना विभक्तयः लिखितवती प्रथमा विभक्ति पश्यतु रमा रमे रमाः प्रथमा रमां रमे रमाः द्वितीया रमया रमाभ्यां रमाभिः तृतीया रमायै रमाभ्यां रमाभ्यः चतुर्थी रमायाः रमाभ्यां रमाभ्यः पंचमी रमायाः रमयोः रमाणां षष्ठी रमायां रमयोः रमासु सप्तमी हे रमे हे रमे हे रमाः इति संबोधना अधुना मेघा शब्द पश्यतु मेघा मेघे मेघाः प्रथमा मेघां मेघे मेघाः द्वितीया मेघया मेघाभ्यां मेघाभिः तृतीया मेघायै मेघाभ्यां मेघाभ्यः चतुर्थी मेघायाः मेघाभ्यां मेघाभ्यः पंचमी मेघायाः मेघयोः मेघाणां षष्ठी मेघायां मेघयोः मेघासु सप्तमी हे मेघे हे मेघे हे मेघाः इति संबोधन अधुना अम्बा शब्द पश्यतु अम्बा अम्बे अम्बाः प्रथमा अम्बां अम्बे अम्बाः द्वितीया अम्बया अम्बाभ्यां अम्बाभिः तृतीया अम्बायै अम्बाभ्यां अम्बेभ्यः अम्बाभ्यः चतुर्थी अम्बायाः अम्बाभ्यां अम्बाभ्यः पंचमी अम्बायाः अम्बयोः अम्बाणां षष्ठी अम्बायाम् अम्बयोः अम्बासु सप्तमी हे अम्बे हे अम्बे हे अम्बाः अर्थ माता अधुना मेघा रमा लता लता अपि पश्यतु लता लते लताः लतां लते लताः लतया लताभ्यां लताभिः लतायै लताभ्यां लताभ्यः लतायाः लताभ्यां लताभ्यः लतायाः लतयोः लतानां लतायां लतयोः लतासु हे लते हे लते हे लताः इति संबोधना अत्र रेश्मा शब्द रम्या शब्द सानिया शब्द गृहपाठ कृते भवन्ति ईकारान्त स्त्रीलिंगम मति बुद्धि मति अर्थ बुद्धि अत्र पश्यन्तु शब्दाः श्रुति स्तुति प्रीति विपणि आकृति सरणी रुचि रुचि अर्थ इच्छा सरणी अर्थ मार्ग आकृति आकार विपणि दुकान प्रीति प्रेम स्तुति प्रशंसा श्रुति वेद अधुना मति शब्द पश्यामः मतिः मति मतयः प्रथमा मतिं मति मतीः द्वितीया मत्या मतिभ्यां मतीभिः तृतीया मत्ये मतये मतिभ्यां मतीभ्यः चतुर्थी मत्याः मतेः मतिभ्यां मतिभ्यः मत्याः मतेः मत्याः मतेः मत्योः मतीनां षष्ठी मत्यां मतौ मत्योः मतीषु सप्तमी हे मते हे मती हे मतयः इति संबोधन श्रुतिशब्द अर्थ वेद श्रुतिः श्रुति श्रुतयः प्रथमा श्रुतिं श्रुती श्रुतिः द्वितीया श्रुत्या श्रुतिभ्यां श्रुतिभिः तृतीया श्रुत्यै अथवा श्रुतये श्रुतिभ्यां श्रुतिभ्यः चतुर्थी श्रुत्याः अथवा श्रुतेः श्रुतिभ्यां श्रुतिभ्यः पंचमी श्रुत्याः अथवा श्रुतेः
श्रुत्योः श्रुतीनां षष्ठी श्रुत्याम् अथवा श्रुतौ श्रुत्योः श्रुतिषु सप्तमी हे श्रुते हे श्रुति हे श्रुतयः इति संबोधन। अधुना स्तुति शब्द अर्थ प्रशंसा। स्तुति स्तुति ही स्तुति स्तुतयः प्रथमा स्तुतिम स्तुति स्तुति ही द्वितीया स्तुत्या स्तुतिभ्यां स्तुतिभिः तृतीया स्तुत्यै स्तुतये स्तुतिभ्यां स्तुतिभ्यः चतुर्थी स्तुत्याः अथवा स्तुतेः स्तुतिभ्यां स्तुतिभ्यः पंचमी स्तुत्याः स्तुतेः स्तुत्योः स्तुतीनां षष्ठी स्तुत्यां स्तुतौ स्तुत्योः स्तुतिषु सप्तमी हे स्तुते हे स्तुति हे स्तुतयः इति संबोधन। भवन्तः सर्वे प्रीति विपणी आकृति सरणी श्रुति शब्दानि चालयित्वा गृहमध्ये चालयित्वा लिखन्तु। शुभमध्याह्नः। अत्र अहम् इकारान्तस्त्रीलिङ्गशब्दानि लिखितवती। अत्र नदी ईकारान्त पश्यतु, एकवचनं द्विवचनं तथा बहुवचनं। नदी शब्द नदी नद्यौ नद्यः प्रथमा, नदीं नद्यौ नदीः द्वितीया, नद्या नदीभ्यां नदीभिः तृतीया, नद्यै नदीभ्यां नदीभ्यः चतुर्थी, नद्याः नदीभ्यां नदीभ्यः पंचमी, नद्याः नद्योः नदीनां षष्ठी, नद्यां नद्योः नदीषु सप्तमी, हे नदी हे नद्योः हे नद्यः इति संबोधन। अधुना नारी शब्द पश्यतु। नारी नार्यौ नार्यः प्रथमा, नारीं नार्यौ नारिः द्वितीया, नार्या नारीभ्यां नारीभिः तृतीया, नार्यै नारीभ्यां नारीभ्यः चतुर्थी, नार्याः नारीभ्यां नारीभ्यः पंचमी, नार्याः नार्योः नारीणां षष्ठी, नार्यां नार्योः नारीषु सप्तमी, हे नारी हे नार्यौ हे नार्यः इति संबोधन। अधुना पत्नी शब्द पश्यतु। पत्नी पत्न्यौ पत्न्यः प्रथमा, पत्नीं पत्न्यौ पत्निः द्वितीया, पत्न्या पति पत्नीभ्यां पत्निभिः तृतीया, पत्न्यै पत्नीभ्यां पत्निभ्यः चतुर्थी, पत्न्याः पत्नीभ्यां पत्निभ्यः पंचमी, पत्न्याः पत्न्योः पत्नीनां षष्ठी, पत्न्यां पत्न्योः पत्नीषु सप्तमी, हे पत्नी हे पत्न्योः हे पत्न्यः इति संबोधन। अधुना गृहपाठं लिखन्तु। जननी शब्द पृथ्वी शब्द विदुषी शब्द रजनी शब्द। पृथ्वी पृथ्वी, विदुषी विद्वान विदुषी विदुषी, रजनी रजनी निशा। गृहपाठं लिखितवन्त भवन्तः सर्वे लिखित। उकारान्त स्त्रीलिङ्गं वधू शब्दः अर्थ बहु, एकवचनं द्विवचनं बहुवचनं। वधुः वध्वौ वध्वः प्रथमा, वधुं वध्वौ वधुः द्वितीया, वध्वा वधूभ्यां वधूभिः तृतीया, वध्वै वधूभ्यां वधूभ्यः चतुर्थी, वध्वाः वधूभ्यां वधूभ्यः पंचमी, वध्वाः वध्वोः वधूनां षष्ठी, वध्वां वध्वोः वधूषु सप्तमी, हे वधौ हे वध्वौ हे वध्वः इति संबोधना।